श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री पादुका सहस्रम प्रभाव पत्तदिः तृतीया। श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि। वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम्। उन्नतानाम् अवनतिः नतानां यत्र चोन्नतिः। वन्दे तद्रङ्गनाथस्य मान्यं पादुकयोर्युगम्। उन्नतानाम् अवनतिः नतानां यत्र चोन्नतिः। निःशेषमम्बरदलं यदि पत्रिका स्यात् सप्तार्णवी यदि समेत्य मशीभवित्री। वक्ता सहस्रवदनः पुरुषः स्वयं चेत् लिख्येत रङ्गपतिपादुकयो प्रभावः। वेदोपब्रह्मण कुतूहलिना निबद्धम् विश्वम्भरा श्रुतिभवेन महर्षिणा यत्। व्यासेन यच्च मधुसूदन पादरक्षे द्वे चक्षुषी त्वदनुभावमवेक्षितुं नः। प्रत्यक्षयन्ति परिशुद्धधियो यतावत् रामायणे रघुपुरन्दर पादरक्षे। शश्वत्प्रपञ्चितमिदं परयैव वृत्त्या संक्षेप विस्तरदशासु तवानुभावम्। अल्पश्रुतैरपि जनैरनुमीयसे त्वं रङ्गेश पादुनियतं निगमोपगीता। सारं तदर्थम् उपब्रह्मयितुं प्रणीतं रामायणं तव महिम्नि यत प्रमाणम्। तिष्ठन्तु श्रुतयस्ततोऽपि महितं जागर्ति तत्पादुके तत्तादृक्रतनाय तावक गुणा ग्रामाय रामायणम्। यस्यासीदरविन्द सम्भववधू मञ्जीरशिञ्जारव स्पर्धा दुर्धर पादबद्धपनितिर्वल्मीक जन्मा कविः। भक्तिप्रह्वपुर प्रभञ्जन जडा वाटी सनीडस्फुरत् चूडारग्वदवासना परिमलस्त्याने स्तुमपादुके। रङ्गक्षोनिबृदङ्घ्रिपद्मयुगली पूर्णप्रपत्ते फलम्। निश्चिन्वन्ति विपश्चितः शमदना नित्यं यदुत्तंसनम्। मातर्माधव पादुके तव गुणान् कस्तोत्मस्तो गदीः। कोटीरेषु यदर्पण प्रणयिनां सेवाक्षणे स्वर्गिणाम्। अन्योन्यं क्षिपतामहं प्रथमिका सम्मर्दकोलाहलम्। विश्वक्सेन विहार वेत्रलतिका कम्पश्चिरालुम्पति। योषिद्भूतदृशन्त्यपोटशकट स्तेमानि वैमानिक रोतस्विन्नुपलम्बनानि बसितो तञ्जत् परीक्षिन्ति च। धूत्यादिष्वपि दुर्वचानि पदयो कृत्यानि मत्वेव यत्। धत्ते तत्प्रणयं तदेव चरणत्राणं वृणे रङ्गिणः। वन्दे तन्मधुकैटभारिबदयोर्मित्रं तदत्र द्वयम्। यत्तद्भक्तिभरानतेन शिरसा यत्र क्वचिद् बिभ्रति। द्वित्र ब्रह्म विनाटिकावधिपद
व्यत्यास शङ्गाभर त्रासोत्कम्पदशा विषं स्थूलधृतिस्त्रैविष्टपाणां गणः पद्माकान्तपदान्तरङ्गविभवोत् रिक्तं पदत्रं भजे यद्भक्त्या नमतां त्रिविष्टपसदां चूडापदेष्वर्पितम् नित्यापीतनकेन्दुदीतिथि सुधा सन्दोहमुच्चैर्वमत् अन्तर्नो न ममान्तमन्तिकलसत् शेषापडच्छद्मना तद्विष्णो परमं पदत्रयुगलं त्रय्यन्तपर्यन्तगम् चिन्तातीतविभूतिकं वितरतु श्रेयांसि भूयांसि नः यत् विक्रान्तिदशा समुत्थितपद प्रस्यन्ति पादस्विनी सख्येनेव सदा न तस्य तनुते मौलौ स्थितिं शूलिनः अम्बुन्यम्बुदिनेरनन्यगतिभिर्मीनैकियद्गम्यते क्लेशेनापि कियत् व्यलङ्गिरबसोत् तुङ्गैप्लवङ्गैश्वरैः विज्ञाता कियति पुनः क्षितिभृता मन्तेन गम्भीरता किं तै केशव पादुका गुणमहां बोधे तटस्था वयम् पदकमलरजोभिर्वासिते रङ्गभर्तुः परिचितनिगमान्ते पादुके धारयन्तः अवधित परिपाकं चन्द्रमुत्तं सयन्ते परिणत भुवनं तत् भद्ममध्यासते वा सकृदपि किल मूर्ध्ना शार्ङ्गिनः पादुके त्वां मनुजमनुवहन्तं देहबन्धव्यपाये उपचरति यतार्हं देववर्गस्त्वदीयः स तु नियमितभृत्यो जोषमास्ते कृतान्तः पदसरसिजमेतत् पादुके रङ्गभर्तुः प्रतिनिधि पदवीं ते गाहते स्वेन भूम्ना तदितमपरता चेत् तिष्ठतस्तस्य नित्यं कथमिव विदितार्हा त्वां भजन्ते महान्तः श्रुतिशिरसि निगूढं कर्मणां चोदितानां त्वदवति विनिवेशं नाधिगन्तुं क्षमाणाम् परिहसति मुरारे पादुके बालिशाणां पशुवद परिशेषान् पण्डितो नाम यज्ञान् जनयितुमलमर्घ्यं दैत्यजित् पादरक्षे नमति महति देवे नाकसिन्धोर्विशीर्णाः मुहुरहिपतिचूडा मौलिरत्नाभिघातात् परिणतलगिमानः पातसामूर्मयस्ते पदसरसिजयोस्त्वं पादुके रङ्गभर्तुः मनसि मुनिजनानां मौलिदेशे श्रुतीनां वचसि च सुकवीनां वर्तसे नित्यमेका तदितमवगतं ते शाश्वतं वैश्वरूप्यम् परिसरविनतानां मूर्ध्नि दुर्वर्णपङ्क्तिं परिणमयसि शौरे पादुके त्वं सुवर्णम् कुहकजनविदूरे सत्पते लब्धवृत्तेः क्वनु खलु विदितस्ते कोऽप्यसौ धातुवातः।